मूकपञ्चशती स्तुतिशतकम् श्लोकास् 41 to 50। नमस्तन्नम्रेभ्यः स्तनकरिमगर्वेण गुरुणा दधानेभ्यश्चूडाभरणम् अमृतस्यन्दिशिशिरम् सदा वास्तव्येभ्यः सविदभुवि कम्पाख्यसरितो यशो व्यापारेभ्यः सुकृतविभवेभ्योरधिपतेः असूयन्ति काचिन् मरकतरुचो नाकिमुकुटी कदम्बं चुम्बन्ति चरणनखचन्द्रांशुपटलैः तमोमुद्रां विद्रावयतु मम काञ्चीनिलयना हरोत्सङ्गः श्रीमन् मणिगृहमहादीपकलिका अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्दाना कान्तिम् निजरुचिविलासैर्जलमुचा स्मरारेस्तारल्यम् मनसि जनयन्ति स्वयमहो गलत्कम्पाशम्पा परिलसति कम्पा परिसरे सुधाडिण्डीरश्रीः स्मितरुचिषु तुण्डीरविषयम् परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्रा स्तबकयतु मे काङ्क्षिततरुम् दृशामैशानीनाम् सुकृतफलपाण्डित्यगरिमा कृपादाराद्रोणी कृपणधिषणानाम् प्रणमताम् निहन्त्री संतापम् निगममुकुटोत्तं सकलिका पराकाञ्ची लीला परिचयवती पर्वतसुता गिराम्नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेषाम् विषमशरवीरध्वजपटी सखी कम्पा नद्याः पदहसितपातो जयुगली पुराणी पायानः पुरमतन साम्राज्यपदवी दरिद्राणां मध्ये दरदलिततापिञ्च सुषमाः स्तनाभोगक्लान्ताः तरुणहरिणाङ्काङ्कितकचाः हरादीनानाना विबुधमुकुटी चुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते विरिवर्तुस्तेमा त्वयि मम गिरां देवि मनसो नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु
प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरम् जननि मयि कामाक्षि करुणा क्षणात्ते कामाक्षी भ्रमरसुषमाशिक्षणगुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदा नरीनर्तु स्वैरम् वचनलहरी निर्जरपुरी सऋद्वीची नीची कर्णपटु आस्ये मम सदा पुरस्तान्मे भूयः प्रशमनपरस्ताद्भवरुजाम् प्रचारस्ते कम्पा तटविहृतिसम्पादिनि दृशोः इमां याञ्चामूरु कुरु सपदि दूरीकुरुतमः परीपाकम् मत्कम् सपदि बुधलोकम् च नय माम्।